di यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवा वसुदे वसुतन्देवं कंसचाडूरमर्दनं देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुं ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रि मम साधर्ममागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम यो निर्महद् ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः भवति भारत सर्वयोनिषु कौन्तेयमूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्यो निरहं बीजप्रदः पिता सत्वं रजस्तमैति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात्प्रकाशकमनामयं सुखसङ्गेन बध्नातिज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्नि कौन्तेयकर्मसङ्गेन देहिनम् तमस्तज्ञान जाऊ विद्धि मोहनम सर्वदेहिना प्रमादालस्य निद्रा बद्नाति भारत सत्वम सुखे संजयति रजह कर्मणि भारत ज्ञानमा वृत्यतु तमः प्रमादे संजयत्युत रजस्तमस्चा विभूय सत्वं भवति भारत रजसत्त्वं तमश्चैव तमस्सत्त्वं रजस्तथा सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानै यदा तदा विद्याद्विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामसमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहवृत् तदुत्तमविदा नमलान प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयो जायते कर्मणः सुकृतस्याहुस्सात्विकं निर्मलं फलं रजसस्तु फलं दुःखमज्ञानन्तमसः सत्त्वात्सञ्जायते ज्ञानं रजसो लोभये वच प्रमादमोहौ प्रमादमोहौतमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यङ्गुणेभ्यः यदा द्रष्टानुपश्यति गुणेभ्यश्च परौ वेति मद्भावं सोदिगच्छति गुणानेतानतीत्यत्री देही देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्ग स्त्री गुणाने तानतीतो भवति प्रभु किमाचार कथन चैता स्त्री गुणानति वर्तते श्री भगवान् उवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टास्मकाञ्चनः तुल्य प्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते माञ्चयोव्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगे शं वासुदेवं व्रजप्रियम् धर्मसंस्थापकौ वीरं कृष्णौ वन्दे जगद्गुरुं श्री कृष्णौ वन्दे जगद्गुरुं जय श्री कृष्ण श्री गुरु चरण सरोज रज निज मुकुरु सुधारि बरनउँ य कुफलचारी बुद्धिहीन तनु जानिके सुमि पवन कुमार बलबुद्धि विद्या मोहि हर कले विकार जय हनुमान ज्ञान सागर जय कपि सति हु लोकौ जागर रामदूत अतुलित बलधामा अञ्जनी पुत्र पवन महावीर विक्रम बजरङ्गी कुमतिनिवार सुमति के सङ्गी कञ्चन परन विराज सुबेसा कानन कुण्डल कुञ्चित केसा हाथ वज्र औ ध्वजा विराजे कान्धे मूज जने रूसाजे शङ्कर सुवन केसरी नन्दन तेज प्रताप महाजगवन्दन विद्यावान कुनीयति चातुर राम का गरीबें को आतुरा प्रभु चरित्र सुनिवे को रसिया राम लखन सीतामन बसिया रूप धरि सिहि दिखावा विकट रूप धरि लङ्क जरावा रूप धरि असुर संहारे रामचन्द्र के काज सवारे लायस जीवन लखन जियाए, जी श्री रघुवीर हर लाए रघुपति कीनि बहुत बड़ाई तुम मम प्रिय सम भाई सहस वदन तुमरो लगावे अस कही श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनि सा नारद सारद सहित अहिसा जम कुबेर दिख पाल जहाँते कवि को विद तुम उपकार सुग्री की नाराम मिलाय राजपद दीना तुम्हारो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानुता ताही जानू प्रभुमुत्रिका मेली मुख माही जल दिला गए अचरज नी दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते ते। राम दुआरे तुम रखवारे वो बोतना आज्ञा बिनु पैसारे सब सुख है तुम्हारी सरना तुम रक्षक काहू को डरना आपन तेज संभारो आप तीनो लोक कापे भूत पिशाच निकट नहीं आवे महावीर सुनावे नासे ना हरे सब पीरा जपत निरंतर हनुमत वीरा ते हनुमान छुडावे मन क्रम वचन ध्यान लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन पल पावे चारों जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदा रहो रघुपति के दासा तुम्हारे भजन राम को पावे जन्म जन्म के दुख बिसरावे अंतकाल रघु पर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा, जो सुमिरे हनुमत बलवीरा जय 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 हनुमान गोसाई कृपा गुरुदेव सत बार पाठ कर कोई सुख हि जो यह पढ़े हनुमान चलीसा हो सिद्धि साखी गौरी सा तुलसीदास सदा चेरा की जय नाथ पवन तनय संकट हरणा मङ्गलमूरतिरूप राम लखन सीता सहित हृदय वसंसुर भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय